ಶ್ರೀಗುರುಭ್ಯೋ ನಮಃ. ಮಹಾವೀರಪಾತ್ರಮಿತಿ ಪ್ರವರ್ಗ್ಯಕರ್ಮಣಿ ಪ್ರಧಾನಾಂಗಂ ಭವತಿ. ತಸ್ಯ ಮಹಾವೀರಪಾತ್ರಸ್ಯ ಸಂಸ್ಕಾರಾರ್ಥಂ ಪಾತ್ರನಿರ್ಮಾಣಕಾಲೆ ಖರಾಂಗಾರೇಷು ಆಸ್ಥಾಪನಮಿತಿ एकः अंशः. स च प्रवर्गीयब्राह्मणे पञ्चमे अनुवाके अभिधीयते. इतः परं चतुर्थे प्रैषमन्त्राः उक्ताः. ऋत्विजः नियोजनार्थं तत्तत्कर्मणि प्रवर्तनार्थं. तस्य पार्थक्येन ब्राह्मणानुवाकः न वर्तते. स्पष्टार्थता अवगाहनेन. इतः परं ब्रह्मन् प्रचरिष्यामोहोतर्घर्ममभिष्टुहीत्याह एष वा एतर्हि बृहस्पतिः इत्यारभ्यते पञ्चमोनुवाकः. तत्र ब्रह्मन् प्रचरिष्यामः होतर्घर्ममभिष्टुहि इति वाक्यद्वयं पूर्वानुवाके यथा वर्तते तथैव अत्रापि पठ्यते. प्रवर्ग्येण इति पदं विहाय भावः बहुधा अत्र आदर्तुं बोधांशान् स्वीकर्तुं च अत्यन्तं युज्यते तमाम्. तत्कथमिति किञ्चित् विचारयामः. यद्यत् कर्म वयं कुर्मः तत्तु गुरोः अनुज्ञया तन्मार्गदर्शने तत्सन्निधौ क्रियते चेत् तदनुमताः ऋत्विजः सुष्ठु कर्म कर्तुं प्रभवन्ति इति भावः. एतत् सम्बोधनस्य तात्पर्यम् एवं प्रदर्शयति भाष्यकारः. कर्मकाले यो ब्रह्मा अस्ति स एव बृहस्पतिस्थानीयः भवति. तस्मै बृहस्पतये कथयित्वा यदा कर्मणः प्रचारं कुर्मः तदा आर्तिवैकल्यनिमित्तः अपराधः न भवति इति भावः. तस्मा एव प्रतिप्रोच्य प्रचरति आत्मनो न आर्त्यै. अस्मिन् अंशे अवधेयः अंशः कुत इति चेत् श्रौतकर्मणां तावत् अतिक्रमणे व्युत्क्रमणे महान् प्रत्यवायः जायते. अतएव क्षमापराधस्तोत्रेपि प्रत्यवायाकुलाख्ये श्रौते कर्मणि का वार्ता इति शङ्करभगवत्पादः आक्षिपति. अतः प्रत्यवायराहित्येन कर्म कर्तुं यदि ऋत्विजः प्रभवेयुः तदा व्युत्पन्नेन ब्रह्मस्थानीयेन ऋत्विजः तस्य प्रात्यक्षिकता अत्यन्तम् अपेक्ष्यते. यदि उपद्रष्टा एवं भूतश्चेत् आत्मनः आर्तिर्न भवति इति कथयितुम् आत्मनः अनार्त्यै. अत्र आत्मशब्दः शरीरमनस्सङ्घातवाच्यः शब्दः. शरीर मनस्सङ्घातवाचकः शब्दः आस्ताम्. यमायत्वा मखायत्वा सूर्यस्य हरसेत्वा इति द्वितीयो मन्त्रः. अस्मिन् ब्राह्मणमपि प्रवर्ग्यकर्मणः देवताः त्रयो भवन्ति. एकः यमः, द्वितीयः मखः, मखो नाम यज्ञः,
तृतीयः सूर्यः इति। यमस्तावत् सूर्यपुत्रः, मखस्तावत् यज्ञः, यदीय शरस्थानीयं प्रवर्ग्यकर्म इति तस्य मुख्यत्वं युज्यते। तृतीयोऽप्यंशः अत्यन्तं रोचमानः वर्तते। सूर्यसम्बन्धितेजार्थं सूर्यमण्डलपर्यन्तं ज्वालाम् उद्गमय इति भाष्यकारस्य वचनम्। अस्मिन् प्रवर्ग्यकर्मणि संतप्ते महावीरपात्रे पयसा सह आज्यस्य प्रक्षेपे सति ज्वालानां उद्गमः अत्यन्तम् ऊर्ध्वभागपर्यन्तं यत् वर्तते तत् सूर्यहरः पर्यन्तं गच्छत् रश्मिवत् रश्मितुल्यं भवति इति भावः सूच्यते। ब्राह्मणवाक्यञ्च एतावा एतस्य देवताः, एताः तिस्रः देवताः एतस्य प्रवर्ग्यकर्मणः देवताः भवन्ति, ताभिः एव एनं प्रवर्ग्यं समर्थयति इति देवतानां समर्थनेनैव कर्म कर्तव्यम् इति। प्रथमतः ब्रह्मणः प्रसवे, द्वितीयः देवतानां समर्थने कर्म कर्तव्यम् इति अंशद्वयम् अत्र आयाति। तप्ताः आपः मदन्त्यः, ताभिः प्रोक्षणं कर्तव्यं। मदन्तीभिः प्रोक्षति तेज एवास्मिन् दधाति। मृण्मयपात्राणां निष्पादनं कथं भवति इति श्रुतिरेव साक्षात् इति कर्तव्यताम् उपदिशति। संभाराणां सर्वेषां मृत्पिण्डेन सह मेलयित्वा मृदयित्वा ततः तस्य सन्तापः कर्तव्यः। सन्तापनात् प्राक् जलेन प्रोक्षणं कर्तव्यम् इति। प्रोक्षणकाले त्रीणि महावीरपात्राणि भवन्ति। येन क्रमेण पात्राणि निर्मितानि तेनैव क्रमेण प्रोक्षणादिसंस्काराः अपि भवेयुः इति श्रुतिरुपदिशति। कुतः इति चेत् अभिपूर्वमेवास्मिन् तेजो दधाति न तु विपर्ययेण। अभिपूर्वम् इत्युक्ते आभिमुख्येन यथा पूर्वं संस्कारो भवेत्। तेन किं भवति? कर्मसु तथा च विद्यायाञ्च ज्यैष्ठ्यं कथं भवति इति चेत् प्रथमतः पितुः, ततः पुत्रस्य, ततः पौत्रस्य, एवम् आनुपूर्वी विद्यार्जने कर्मजनितपुण्यार्जने च भवेत्। तदेव यजमानस्य तेजोहेतुत्वं साधयति इति भावः। पितृपुत्रादिक्रमेणैव तेजः सम्पद्यते इति भाष्यकारस्य वचनम्। अतः प्रथमातिक्रमणे मानाभावात् इति मीमांसकमर्यादा या वर्तते तदनुसारेणैव अस्माभिरपि प्रथमावस्थितिम् अविस्मृत्य अग्रे गन्तव्यम् इति व्यवहारेपि किञ्चित् लक्षणम् उपदिश्यते। इतः परं बहूनि कर्माणि तत्र उपदिष्टानि, अवान्तरकर्माणि उपदिष्टानि। तत्र कर्मोपदेशकाले अस्माभिः एको बोधः नितराम् अवधेयः। अत्यन्तं स्वल्पमेव कर्म, अल्पीय एव साधनम् इति अस्माभिः कदाचिदपि उपेक्षा न कर्तव्या इति। एकैकस्यां क्रियायां महानर्थः गूढः वर्तते इति बोधयितुं प्रवर्तते श्रुतिः। त्रिः प्रोक्षति त्रियावृद्धियज्ञः इति। यज्ञस्य आवृत्तित्रयोपेतत्वं
कथम् इति चेत् त्रीणि सवनानि भवन्ति प्रातःसवनं माध्यन्दिनं सवनं तृतीयसवनम् इति अतः त्रिः प्रोक्षणेन सवनत्रययुक्तः यज्ञः समृद्धः भवति इति भावः इतः परं होतर्घर्ममभिष्टुः इति पूर्वानुवाके होतप्रैषमनुसृत्य होत घर्मऋचः ब्रवीति ब्रह्मजज्ञानमिति पुरस्तात् प्रतिपद्यते इत्यारभ्यते तत्तु अस्मिन्नेव घटके उत्तरत्र विव्रियते होतान्वाह रक्षसामपहत्यै होतुः अनुवचनेन यज्ञविघातिनां रक्षसां यज्ञविघातिनां बहूनां विषयाणाम् अपघातः भवति अपहतिः कथमिति चेत् रक्षशब्देन यः कश्चन कृष्णवर्णशरीरः दंष्ट्रावान् शृङ्गी अत्यन्तं क्रूरः विकृतरूपवान् पुरुषो वा राक्षसी वा भवति इति मा मन्येथाः यज्ञविघातकत्वं बहुधा भवति तूष्णीं वार्तालापेन अप्रसक्तविषयेषु मनः निस्सरणेन स्वापेन अनवधानेन एते सर्वेपि विषयाः एतादृशाः इतरेपि यज्ञविघातिन एव रक्षोरूपाः भवन्ति तेषां सर्वेषां निस्सरणेन यज्ञस्य अपहतिः व्यावर्त्यते यज्ञस्य अपहतिः व्यावर्त्यते एतत्तु वयं प्रसङ्गवशात् निरूपयामः कर्म एतावत्पर्यन्तम् अनारब्धमिति कृत्वा अत्यन्तं व्यस्ताः व्यग्राः विषयान्तरव्यापृताः जनाः भवन्ति ऋत्विजोपि यदा होता अन्वः ॐ भूर्भुवः स्वः हिं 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 इति हिङ्कारेण वा शंसनेन वा यदा आरभते होता तदा होतुः अनुवचनं श्रुत्वा यज्ञकर्म समारब्धमिति सर्वे सावधानाः भवन्ति इति यज्ञस्य अपहतिर्न भवति सर्वे सावधानाः भवन्ति इति च ध्वनिः अत्र व्यज्यते होत्र पापठ्यमानानां मन्त्राणां विषये कश्चन विशेषः दृश्यते त्रिष्टुभः सतीर्गागत्रीरिवान्वाः गागत्रो हि प्राणः प्राणमेव गजमाने दधाति इति ब्रह्मजज्ञानमिति पुरस्तात् प्रतिपद्यते इत्यादि मन्त्राः सर्वा अपि त्रिष्टुभः त्रिष्टुभां ऋचां गागत्रीत्वेन पठनमत्र विधीयते गागत्रत्वात् प्राणस्य इति तत्र हेतुः अयि भोः त्रिष्टुभिः ऋचि एकादशाक्षराणि भवन्ति गागत्र्यान्तु अष्टाक्षराण्येव भवन्ति कथं त्रिष्टुभां गागत्रीत्वेन पठनं साध्यते इति शङ्का समुदियात् क्वचित् तदर्थं भाष्यकारः स्पष्टं समाधत्ते गायत्रीरूपेण त्रिष्टुभः ध्यायन् पठेत् इति एतच्च सौमिककाण्डे स्पष्टतया आम्नागते
त्रयोदशाक्षरा सती सा प्राप्यन्यवर्तत तस्यै द्वे अक्षरे अमीयेताम् इति। त्रिष्टुभः द्वे अक्षरे विनष्टे आस्ताम् ते द्वे अक्षरे समादाय गायत्री इह भूमिमुपागता। तावत्पर्यन्तं चतुरक्षरत्वं गायत्र्याः प्रसिद्धमासीत्। त्रिष्टुभः सकाशात् अक्षरद्वयं जगत्याः सकाशात् अक्षरद्वयञ्च समादाय गायत्री द्विगुणिता बभूव। अत एव गायत्र्याः अष्टाक्षरत्वम् इति कृत्वा छन्दसोः उभयोरपि सम्बन्धस्तु श्रौतप्रसिद्ध एव इति वचनञ्च अत्र स्मर्तुम् अवकाशः वर्तते। पुनश्च गायत्रत्वेन सम्भावितानां त्रिष्टुं मन्त्राणां पाठेन यजमाने प्राणप्रतिष्ठा भवतीति प्रयोजनम् उपदिश्यते। गायत्र्याः प्राणसम्बन्धः कथं भूत इति वाजसनेयिनः समामनन्ति। प्राणा वै गजाः तत्प्राणान् तत्रे तद्यत् गजांस्तत्रे तस्माद् गायत्री नाम। गजान् त्रायतीति गायत्री इति प्राणरक्षिणी गायत्री भवति इति अपरोपविशेषः अत्र अनुसन्धेयः भवति। अनुवचनकाले व्यापारान्तरं मा भूत् विस्मृत्य वा कार्यान्तरदर्शनेन वा अथवा चेतोहारित्वेन कदाचित् विमनाः ऋत्विङ् मा भूदिति निषेधार्थं सन्ततमन्वाः प्राणानामन्नाद्यस्य सन्तत्यै अथो रक्षसामपहत्यै एकामृचमुक्त्वा किञ्चित् अवसानं कृत्वा व्यवधानेन पुनरारम्भः एवं चेत् क्रियते तत् अनुवचनं न भवति। अतः अन्यद्वाग्व्यापारं न कुर्यात् इति सान्तत्यस्य लक्षणं भवति। अनेन प्राणाः अविच्छिन्नाः भवन्ति। प्राणानाम् अविच्छेदाय यत् अन्नाद्यत्वमपेक्षितं तच्च अविच्छिन्नमेव भवति। एवम् अन्नाद्यसमृद्ध्या प्राणरक्षित्या च रक्षसाम् अपहतिः भवति। यज्ञविघातकानां सर्वेषां दूरतो निस्सारणं भवति इति विशेषः। अन्यच्च यत्परिमिता अनुब्रूयात् परिमितमवरुन्धीत अपरिमिता अन्वाः अपरिमितस्यावरुद्ध्यै। परिमितानां ऋचां पाठे परिमितमेव फलं लभ्येत। अपरिमितानां ऋचां पाठे तु अपरिमितं फलं लभ्येत। तद्भावे तद्भावः तदभावे तदभावः इति तार्किकफक्किकायाम् अन्वयव्यतिरेकक्रमेण अत्र फलोपलब्धिः श्रुत्या प्रदर्श्यते। इतः परं वेदस्य दर्भमयत्वं वारयितुं मौञ्जत्वं विधीयते। शिरो वा एतद्यज्ञस्य यत्प्रवर्ग्यः ऊरुङ्मुञ्जाः यन्मौञ्जो वेदो भवति ऊर्जैव यज्ञस्य शिरः समर्धगति। मुञ्जाः तृणविशेषाः तेषाम् ऊर्ग्रूपत्वं श्रुत्या उपदिश्यते। वेदस्य मौञ्जत्वे सति ऊर्ग्रूपेण वेदेन यज्ञस्य समृद्धिर्भवति इति। अयं वेदः प्रोक्षणकाले नितराम् उपयुज्यते। इतः परं कल्पः एवं वर्तते। स्रुवेण आहवनीये जुहोत् यध्वर्युः इति।
प्राणागस्वाहा व्यानागस्वाहा पानागस्वाहा इति तिस्रः आहुतयः चक्षुषे स्वाहा श्रोत्रागस्वाहा इति इन्द्रियदेवते द्वे मनसे स्वाहा वाचे सरस्वत्यै स्वाहा इति मनसः शब्दात्मिकायाः वाचश्च संस्तवः सप्तमं दक्षागस्वाहा क्रतवे स्वाहा दक्षो नाम उत्साहः क्रतुर्नाम सङ्कल्पः नवदेवताः ओजसे स्वाहा बलागस्वाहा ओजो नाम अष्टमो धातुः तस्य कार्यमेव बलं भवति इति एकादश आहुतयः एतैर्मन्त्रैः साध्यान् होमान् विधत्ते एताः एकादशाहुतयः प्राणाहुतयः इति कथ्यन्ते अनेन यजमाने प्राणान् दधाति दुधाय धारणपोषणयोः इति खलु धातुः धात्वर्थः तेन प्राणाहुतिभिः यजमाने प्राणस्य धारणं पोषणञ्च भवति इति यद्यपि प्रवर्ग्यकर्मणि एताः प्राणाहुतयः उपदिष्टाः अन्यत्रापि यदा यजमानस्य प्राणधारणम् अभिप्रेयते तत्रापि कथञ्चित् जपरूपेण वा होमरूपेण वा उपयोक्तुं शक्यत इति च भाति सप्तसङ्ख्यापक्षः यदि वर्तते चेत् तत्र सप्तजुहोति सप्तमीशीर्षण्याः प्राणाः प्राणानेवास्मिन् दधाति इति कस्यचिन् मनुष्यस्य यस्य कस्यचिन् मनुष्यस्य मुखे सप्तच्छिद्राणि भवन्ति मुखमेकं नासिकाविवरद्वयं कर्णविवरद्वयम् अक्षिविवरद्वयं चेति सप्त मनुष्यस्य शरीरात् बहिरागच्छन् वायुः प्राणरूपेण कथ्यते प्राणशब्देन अभिधीयते अतः सप्तप्राणाहुतिसमर्पणेन शिरोगतप्राणस्थानीयान् सप्तापि समर्धयितुं शक्नुते यजमानः इतः परं देवस्त्वा सविता मध्वा नक्तु इति श्रुवेण आहवनीये उपरि महावीरम् अङ्क्त्वा महावीरपात्रम् अनक्ति तेन लेपनेन अत्यन्तम् औष्ण्यसम्भवेपि पात्रस्य ध्वंसो मा भूत् इत्यभिप्रायः तेजसैवैनमनक्ति इति ततः भुवि रुक्मन्निधाय अग्निसम्पातात् सन्तापात् रक्षां प्रार्थयति पृथिवीं तपसस्त्रागस्व इति हिरण्यमुपास्यति अस्याः पृथिव्याः अनतिदाहाय इति अनेन किं सूच्यते यत्र क्वापि अस्माभिः अग्नेः प्रज्वलनं भवति चेत् पृथिव्याः उपरि साक्षात् अग्निरेव प्रज्वाल्यते चेत् अधस्ताद्वर्तमानानाम् अत्यन्ततापः दाहः जायते तन्मा भूदिति किञ्चित् तत्र अन्तर्धानं कृत्वा अन्तर्धिम् अनुसृत्य प्रज्वलनं कर्तव्यमिति बोधो जायते अत्रैव न ब्रह्मजज्ञानमिति पुरस्तादुपदधाति ब्रह्ममुखा वै प्रजापतिः प्रजा असृगता इत्यादिष्वपि चयनप्रकरणे च रुक्मोपधानं विधीयते इतः परं रुक्मस्य उपरि प्रदीप्तानां मुञ्जानां प्रक्षेपं विधत्ते मुञ्जाः प्रज्वाल्यन्ते ताभिः ज्वालाभिः महावीरपात्राणि सन्तप्यन्ते इति तत्र क्रिया
अग्निः सर्वदेवता स्वरूपो भवति इति श्रुतिप्रसिद्धिर्वर्तते। अग्निः सर्वा देवताः इति। कदाचित् बिभ्यतः देवाः सर्वे अपि अग्निमेव प्राविशन् इति च सौविककाण्डे पश्यामः। एवं सर्वरूपः अग्निः प्रवर्ग्यं संस्कृत्य देवतासु यज्ञशिरः प्रतिष्ठां कुरुते इति विशेषः अत्र लभ्यते। अर्चिरसि शोचिरसि ज्योतिरसि तपोसि। अनेन मन्त्रेण तेज एवास्मिन् ब्रह्मवर्चसं दधाति। अत्र तेजश्शब्दः शब्दस्य निर्वचनमेवं वर्तते, शरीरकान्तिः। शरीरकान्तिः तेजः। श्रुताध्ययनसम्पत्तिः ब्रह्मवर्चसम्। सर्वस्मिन्नपि अनुष्ठातरि शरीरकान्तिः श्रुताध्ययनसम्पत्तिः इत्युभयम् अपेक्षितं वर्तते इति स्मारयितुं तेजो ब्रह्मवर्चसयोः स्मरणं भवति। सगुंसीदस्वभागुम् असीत्याह। महान् असि हे महावीरपात्र, त्वं संसीदस्व। येषु अंगारेषु सम्यक् प्रतिष्ठितो भव इत्युक्त्वा हे अग्ने अरुषम् अरोषणं विधूमं कुरु इत्यपि च अग्निः प्रार्थ्यते। प्रौढस्य कर्मणः हेतुत्वात् महच्छब्दार्थश्च युज्यते इति भाष्यकारवचनम्। महावीरम् अनक्ति अभिपूरगति च इति कल्पः। अंजन्तिगं प्रथगन्तो न विप्राः वपावन्तन्नाग्निना तपन्तः पितुर्न पुत्र उपसि प्रेष्ठः आधर्मो अग्निमृतगन्न सादीत् इति मन्त्रः। विप्राः ब्राह्मणाः वपावन्तं मध्ये रन्ध्रयुक्तं महावीरं प्रथगन्तः वर्तन्ते ते अंजन्ति घृतेन अक्तं कुर्वन्ति अग्निना न तपन्तः अग्निना दाहम् अकुर्वन्तः अंजनाभावे हि अतितापेन महावीरस्य भङ्गोऽपि प्रसज्यते। तत्र दृष्टान्तः कथं वर्तते इति चेत् अग्नौ महावीरस्थापनं पितुः उपसि अन्तिके। उपसि शब्देन अन्तिकत्वं लक्ष्यते। पितुः समीपे अन्तिके प्रेष्ठः अत्यन्तं प्रियः पुत्रः यथा उपस्थे उपविशति तथैव अग्नेः अंगारेषु मध्ये अयं महावीरः तत्र अवस्थितो भवति इति अग्नेः प्रेष्ठत्वं महावीरस्य प्रतिपाद्यते। तथा च अध्यधिमहावीरम् असंस्पृशन् यजमानः प्राञ्चं प्रादेशं धारयमाणः जपति अनाधृष्ट्या पुरस्तात् अग्नेराधिपत्ये इत्येतानि यजूंषि वर्तन्ते इति यजमानस्य किञ्चित् जपकर्म सम्बध्यते। आजुर्वेदाः प्रजां मेदाः प्राणं मेदाः श्रोत्रं मेदाः ब्रह्ममेदाः क्षत्रमेदाः इति सप्तफलानि प्रार्थयन् यजमानः तेजः वर्चः यशः तपः मनः एतत् पञ्चकञ्च मम शरीरे मनसि सदा सम्पन्नं भूयात् इति प्रार्थयति। अत्रैको विचारः वर्तते।
किमर्थं कर्म इतत् प्रचर्यते इति चेत् आशीरर्थम् इति स्पष्टार्थतया श्रुतिः बहुत्र प्रतिपादयति। यज्ञस्य आशीः कथं भवति इति चेत् आशा आस्ते यज्ञजवानः आजुराशा आस्ते सुप्रजास्त्वमाशा आस्ते इत्येतानि वाक्यानि प्रधानहोमादनन्तरम् इष्टिषु होत्रा पठ्यन्ते। एवन्नामकः एतन्नक्षत्रजातः अयं यजमानः एतत् सर्वम् आशास्ते यदनेन हविषा आशास्ते तत् अस्यात् तत् रुद्ध्यात् इति आशीर्भवति, आशीर्वचनं भवति होत्र। अत्र कर्मणि होत्र केवलम् अनुवचनमेव घर्मरुचामेव तत्र पाठेन तत्र आशीर्न वर्तते खलु इति चेत् पुरस्तादाशीः खलु वा अन्यो यज्ञः उपरिष्टादाशीरन्यः इति। इष्टिषु होत्र आशीर्वचनानि क्रियन्ते। अत्र तु यजमानेन स्वयम् आशीर्वाचनं भवति इति अत्र विशेषः। अनाधृष्य पुरस्तादिति यदेता निगजोगुष्याः शीर्षत एव यज्ञस्य यजमान आशिषो वरुन्धे। शीर्षतः यज्ञशिरोरूपेण प्रवर्ग्येणैव प्रवर्ग्यकर्मण्युक्तवचनेनैव पुरस्तादाशीः प्रधानाहुतेः प्रागेव आशीः अत्र उच्यते इति प्रवर्ग्यकर्मणः पुरस्तादाशीर्विशेषः स्मार्यते। आयुः पुरस्तादाः पुरस्तात् स्थित्वा प्रथमम् आयुष्य वृद्ध्या एव यस्य कस्यचित् कर्मणः प्रवृत्तिर्भवति इति प्रथमतः प्रार्थनीयम् आयुः। ततः प्रजां दक्षिणतः अस्मत्सम्प्रदायस्य अस्मत्सम्पत्तेः अग्रे गमनार्थं प्रजा अपेक्षिता वर्तते इति प्रजायाः तदनन्तरस्थानं। प्राणं पश्चात् प्रजासम्पादनार्थं प्राणस्य वृद्धिरपेक्षितेति तृतीयं। श्रोत्रमुत्तरतः श्रोत्रशब्दः श्रुतस्य विद्या समुपलब्धेः उपलक्षणेन श्रोत्रशब्दः स्वीकार्यः भवति। विधृतिमुपरिष्टात् विशेषधैर्ययुक्तः यजमानः एतत् सर्वं प्राप्नुयादिति भावः। प्राणानेवास्मै समीचो दधाति। विधृतिशब्देन ब्रह्मक्षत्रादयः उपर्युक्ताः सर्वेपि गुणाः प्रार्थ्यन्त इति च विशेषः द्रष्टव्यः। मनोरश्वासि भूरि पुत्रेति मामभिमृशति इति भूम्याः संस्पर्शः क्रियते। विश्वाभ्योमानाष्ट्राभ्यः पाहि सूपसदा मे भूया मामाहि गुंसीः। मनोः अश्वा इत्यत्र मनुशब्देन मनुष्याणाम् अश्वा नाम व्यापिका भूमिः। एतावन्तः मनुष्याः अत्र निवसनम् इच्छन्ति चेत् तेषां सर्वेषाम् अवकाशप्रदानाय सर्वव्यापिका इयं भूमिर्भवेत् इति भावः। भूरिपुत्रः नाम बहुभिः पुत्रैः सन्तानैः युक्ता इयं प्राणिनः भूमेः उत्पन्नत्वात् ते सर्वे भूमेरेव पुत्राः। एतत् शब्दप्रयोगेण मनोरश्वासि भूरिपुत्रा नाम भूरिशब्देन बाहुल्यं लक्ष्यते। इमे प्राणिनः सर्वेपि भूमेरेव पुत्राः भूपुत्राः वर्तन्ते। यथा मनुष्याणां भूमौ अधिकारः तादृश एव अधिकारः अन्येषामपि प्राणिनां वर्तत इति कृत्वा मनुष्यः सर्वान् प्राणिनः दमयन् दाम्यन् तेषाम् अत्यन्तं हानिं कुर्वाणः न जीवेत्। सर्वेपि भूपुत्राः एव समानाधिकारिण एवेति सन्देशोऽप्यत्र श्रुत्या प्राप्यते। सूपसदा मे भूया मामाहि गुंसीः। एवं वचनेन विश्वाभ्यः नाष्ट्राभ्यः मा पाहि इत्युक्ते सति
नाष्ट्रशब्देन नश अदर्शने इति धातुः लक्ष्यते। विनाशकारिणः ये ये हेतवः वर्तन्ते तेभ्यः सर्वेभ्योऽपि अस्मान् पाहि, न केवलं मनुष्यान्, अस्मत् सहचारिणः सर्वानपि प्राणिनः पाहि इति भूमिरेव प्रार्थ्यते। सोपसदा सुखेन सेवितुं योग्या भूयाः इति पृथिवीमभिमृशन् प्रार्थयति। अत्र ब्राह्मणवचनम् एवं पश्यामः। ईश्वरो वा एष दिशो नोन्मदितो यन्दिशो न व्यास्थापयन्ति। यदि बह्वीः दिशः अनुक्रामन्तः गच्छेम तदा कस्यां दिशायां वयं वर्तामहे इति चित्तभ्रमणं भवति। तत् सत्यं खलु। अधुनापि अक्षिणी निमीलयन् वा उन्मीलयन् वा यदा वयम् अस्माकमेव पुरतः अस्माकमेव परितः आत्मप्रदक्षिणं कुर्मश्चेत् भूयो भूयः तदा कस्यां दिशायां वर्तामः इति तत्र चित्तभ्रमः भवति। अतः मनोरश्वासि भूरिपुत्र इति वचनम्। अनेन एकं बोधं वयं प्राप्नुमः। एकं विषयं विहाय सर्वेष्वपि विषयेषु सर्वेष्वपि देवेषु सर्वेष्वपि देशेषु बहुवारं बम्भ्रम्यमाणाः वयं चित्तविक्षेपं प्राप्नुमः। अतः अस्माकं मूलभूमिः का इति अवश्यं मनसि अवधाय अस्माभिः प्रवर्तितव्यं। मूलम् उत्सृज्य। अतः एव आन्ध्रभाषायाम् एका प्रहेलिका वर्तते, नेल विडचि सामु। भूमिं विहाय भूमिमुत्सृज्य यत्र क्वचित् अस्माभिः तत्र उत्पतितुं प्रयत्नः न कर्तव्यः। यत्र क्वापि गच्छेम पुनः इमामेव भूमिम् आश्रयेम इति कथयितुम् अस्यामेव प्रतितिष्ठति अनुन्मादाय। यदि भूमौ प्रतिष्ठितो वर्तते चेत् तस्य उन्मादः न भवति। यदा स्वकीयम् आधारम् अविस्मृत्य स्वकीयानि कार्याणि चिकीर्षति तदा उन्माद एव न भवति इत्यपि च महान् बोधः अत्र लभ्यते। तपोष्वग्ने अन्तरागुम् अमित्रान् तपाशगुं समररुषः परस्य तपावसो चिकितानो अचित्तान् वितेतिष्ठन्ता मजर अयासः। वासहेतुः अयं वह्निः। वासो अग्ने विश्वरूप संव्यगस्व विभावसो इत्यपि च यस्य कस्यचिन् मनुष्यस्य वासे अग्निरेव प्रधानं निमित्तं भवति। तेजसः अभावे सति तत्र निवसने महान् क्लेशः जायते। अतः चिकितानः सर्वाभिज्ञः अयं वासहेतुः अग्निः। अयं प्रार्थ्यते चित्तरहितान् विरोधिनस्तप। समीचीनं वैदिकं कर्म कर्तुं वयं प्रवृत्ताः। तादृशकर्मणः विघातिनः ये भवन्ति चित्तरहिताः वेदमार्गविरोधिनः वर्तन्ते तान् सर्वान् स्तप। अस्य पात्रस्य तापः नाम कर्म विरोधिनः सर्वानपि तप इति तत्र रक्षां प्रार्थयति। ततः वयं किं भवेम? अजराः अयासः जरामरणविहीनाः आयासरहिताश्च। यद्यग्निरेव अस्माकं रक्षां कर्तुं प्रक्रामति तदा वयं सर्वम् आयासरहिताः भूयास्म इति आशंसनञ्च अत्र श्रूयते। चितस्थपरिचितः इति प्रदक्षिणम् अङ्गारैः पर्यूह्य स्वाहा मरुद्भिः परिश्रगस्वेति मन्त्रशेषः समूहरूपाः भवता अपचितिमेवास्मिन् दधाति। तत्र महावीरपात्रस्य अङ्गारस्थापनेन दूरतः पश्यताम् एवं दर्शनं भवति। यदा कश्चित् अपचितिमान् पूजनीयः मध्ये वर्तते चेत् तत्सेवकाः परितः
उपविश्य भूमाम् उपविश्य तस्य सेवां कुर्वन्ति, सेवां विदधते। एवमेव अत्यन्तं विराजते महावीरपात्रम् इति राज्ञः अथवा गुरोः सकाशात् वर्तमानान् सेवकान् अङ्गारेषु रूपगतिश्रुतिः इति रूपकालङ्कारञ्च अत्र वयं दिदृक्षामः। इतः परं शिरो वा एतद्यज्ञस्य यत्प्रवर्ग्यः असौ खलु वा आदित्यप्रवर्ग्यः तस्य मरुतो रश्मजः। एकस्मिन्नेव महावीरपात्रे प्रथमतः सूर्यदेवताकत्वं, यमदेवताकत्वं, यज्ञरूपत्वं च प्रदर्शितम्। अधुना आदित्यरूपत्वं प्रदर्श्यते। आदित्यः यदा उदेति आदित्यस्य सविधे वर्तमानाः रश्मजः अधस्तादायान्ति। ते रश्मजः मरुद्रूपेण भूमिं प्रविशन्ति, वातावरणं प्रविशन्ति इति च वैज्ञानिकप्रसिद्धिः। सैव प्रसिद्धिरत्र प्रदर्श्यते। तस्य मरुतो रश्मजः स्वाहा मरुद्भिः परिश्रगस्वेद्यः। असौ आदित्यः अमुष्मिन् लोके रश्मिभिः पर्यूढः। राजा च सभायां विशा सभासदैः पर्यूढः वर्तते। ग्रामणीश्च ग्रामनायकश्च सजातैः जनैः पर्यूढः वर्तते। एवमेव अयं महावीरः अङ्गारैः पर्यूढो वर्तते इति अत्रापि रूपकालङ्कारप्रदर्शनं वयं द्रष्टुमिच्छामः। यद्यपि अलङ्कारः, शब्दालङ्कारः, अर्थालङ्कारः रोचते अस्मभ्यं, तत्र वर्तमानं बोधं वयं न विस्मरेम। अचेतने पात्रे भगवतः रूपं द्रष्टुं वयं प्रयतेम, तथा प्रयतनीयम्। यत्किञ्चिन् मन्दिरम् अस्माभिः निर्मीयते, निर्मिते मन्दिरे काचन शिला प्रतिष्ठाप्यते, तामेव शिलां वयं देवरूपेण मन्यमानाः पूजयेम। एवञ्चेत् या काचित् शिला, यत्किञ्चित् दारु, यत्किञ्चित् पाषाणं देवरूपेण भावयितुं योग्यं वर्तते चेत् कृत्स्ने जगति सर्वोऽप्यणुः देवरूपत्वेनैव भवेत् इत्यपि च बोधः अस्माभिः कदाचित् लभ्यत इति प्रदर्शयितुम् अस्माकं ऋषिपरम्परा च एवं निरूपयति। यत्किञ्चित् पूज्यभावेन अस्माभिः आद्रियते चेत्, सम्पूज्यते चेत् अवश्यं फलं भावि इति। तदेव अस्माभिः अधुना अत्र महावीरपात्रे अचेतनरूपके लभ्यते। सः आदित्यरूपेण, राजरूपेण, ग्रामणीरूपेण, अग्निरूपेण, सूर्यरूपेण अग्रतः कृत्वा अर्हन् बिभर्षि सायकारिधन्व अर्हन् निष्कङ्गजतं विश्वरूपम् अर्हन् निदन्तगसे विश्वमभुवं नवा ओजीयो रुद्रत्वदस्ति इत्यनेन मन्त्रेण श्रुतिः प्रदर्शयति। तथा च ओषदेवताकत्वं च तत्र प्रदर्श्यते। एवं रुद्ररूपत्वेन पूषरूपत्वेन च श्रुतिः महावीरपात्रम् उद्भावयितुं शिक्षयति। एवं चेत् अस्माकं भावनाविशेषम् अनुसृत्य यस्मिन् कस्मिंश्चिदपि सर्वव्यापकं ब्रह्म अवश्यं द्रष्टुं शक्यते इति अद्वैतसिद्धान्तपरम्परा विशेषं पूर्वकाण्डे अर्थात कर्मकाण्डे उपदिष्टेषु कर्मसु अवान्तरकर्मसु
यजनकर्मसु तदन्येष्वपि वैदिककर्मसु द्रष्टुं शक्यते इति पूर्वोत्तरसिद्धान्तभेदः काल्पनिक एव। वस्तुतस्तु सः भेदः अध्यस्तमात्रः इत्यपि च परमसिद्धान्तम् उपोद्बलयितुं प्रवर्ग्यकर्मणि अत्र महावीरप्रतिष्ठापनावसरः अस्मान् बहुधा बोधयति इति शम्।